दत्तात्रेयं प्रियदैवतं सर्वात्मकं विश्वम्भरं करुणार्णवं विपदाहरं चिन्मयं प्रणमाम्यहं बालरूपं हास्यवदनं शङ्खचक्रयुतं प्रभुं धेनुसंहितं त्रिशूलपाणिं चिन्मयं प्रणमाम्यहम् षड्भुजं स्तवनप्रियं त्रिगुणात्मकं भवतारकं शिवकारकं सुरवन्दितं चिन्मयं प्रणमाम्यहं प्रणवगायनतोषितं प्रणवपद्मैः पूजितं प्रणवात्मकं परमेश्वरं चिन्मयं प्रणमाम्यहं कोटिभास्करसदृशं तेजस्विनं तेजोमयम् सद्गुरुं गुरूणां गुरुं चिन्मयं प्रणमाम्यहम् विश्वनाटकचालकं ज्ञानगम्यं निर्गुणं भक्तकारणसम्भूतं चिन्मयं प्रणमाम्यहं बालयोगि ध्यानमग्नं त्रिविधतापनिवारकं दीननाथं सिद्धिदं चिन्मयं प्रणमाम्यहम् जनकजननी बन्धुसुहृदाः आप्तसर्वास्त्वं मम ये हि ये हि श्मतृगामिन् चिन्मयप्रकटीभव इति श्रीदत्तात्रेयाय चिन्मयाष्टकम्